श्रीमन्नारायणीयं दशकं 94 तत्त्वज्ञान उत्पत्तिः शुद्धा निष्कामधर्मैः प्रवरगुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादि व्यपगतमखिल व्याप्तमावेदयन्ते नानात्वस्थौल्यकार्ष्यादितु गुणजवपुश्शङ्कतोऽध्यासितं ते वह्नेर्दारुप्रभेदेषु इव महदनुता दीप्तता शान्ततादी आचार्याख्य अदरस्तारणे समनुमिल शिष्यरूपोत्तरारण्यावेदोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाने कर्मालीवासनात् कृततनुभुवन भ्रान्तिकान्तारपुरे दाह्या भावेन विद्या शिखिनि च विरते त्वन्मयी कल्ववस्था एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरूपायः नैकान्तात्यन्तिकास्ते कृषिवदगद षड्गुण्यषट्कर्मयोगाः दुर्वैकल्यैरकल्या अपि निगमपताः तत्फलान्यप्यवाप्ताः मत्तास्त्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्तान् विषादान् त्वल्लोकादन्यलोकः क्वनु भयरहितो यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसति पद्मभूपद्मनाभ एवं भावे त्वधर्मार्जितबहुतमसां का कथा नारकाणां तन्मे त्वं छिन्दिबन्धं वरद कृपणबन्धो कृपापूरसिन्धो यातार्त्या त्वन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ माया विद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवती च विभा तावती तावदेको भङ्के देहद्रुमस्थो विषयफलरसान् नापरो निर्व्यतात्मा जीवन्मुक्तत्वमेवं विधिमिति वचसा किं फलं दूरदूरे तन्नामाशुद्धबुद्धेः न च लघुमनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णो कृषीष्टाः त्वयि कृतसकल प्रार्पणं भक्तिवारं येन स्यामंशु किञ्चित् गुरुवचनमिलत् वत्प्रबोधस्त्वदात्मा शब्दब्रह्मण्यपीह प्रयतितमनसः त्वां न जानन्ति केचित् कष्टं वन्द्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामाः सकलमलहराः दिव्यलीलावताराः सच्चित्सान्द्रं च रूपं तव न निगदितं तां न वाचं ब्रियासम् यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावः त्वदनुभजनमेवात्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्री
प्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजा नतिनुतिगुणकर्मानुकीर्त्यादरोऽपि यद्यल्लभ्येत तत्तव समुपहृतं देवदासोऽस्मि तेऽहं त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्मनिर्मायमेव सूर्याग्निब्राह्मणात्मा दिशु लसितचतुर्बाहुमाराधये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः ऐक्यं ते दानहोम व्रतनियमतपः साङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रं भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णवातालयेश नारायणा अखिलगुरो भगवान् नमस्ते।